श्रीहरये नमः. श्रीमद्भागवत माहात्म्यम अध्यायम 6 श्लोकங்கள் 51 முதல். दरिद्रश्च क्षयीरोहि निर्भाग्यः पापकर्मवान् अनपत्यो मोक्षकामः शृणुयाच्च कथामिमाम् अपुष्पाकाकवन्द्या च वन्द्या या च मृतार्भका श्रवद्गर्भा च या नारी तया श्राव्या प्रयत्नतः एतेषु विधिना श्रावे तदक्षयतरं भवेत्. अत्युत्तमा कथा दिव्या कोटियज्ञफलप्रदा. एवं कृत्वा व्रतविधिम् उद्यापनमताचरेत्. जन्माष्टमी व्रतमिव कर्तव्यं फलकाङ्क्षिभिः. अकिञ्चनेषु भक्तेषु प्रायो नोद्यापनाग्रहः. श्रवणेनैव पूतास्ते निष्कामा वैष्णवा यतः. एवं नगाः यज्ञेऽस्मिन् समाप्ते श्रोतृभिस्तदा पुस्तकस्य च वक्तुश्च पूजाकार्यातिभक्तितः प्रसादतुलसीमाला श्रोतृभ्यश्चातदीयतां. मृदङ्गताळललितं कर्तव्यं कीर्तनं ततः जयशब्दं नमःशब्दं शङ्खशब्दं च कारयेत्. विप्रेभ्यो याचकेभ्यश्च वित्तमन्नं च दीयताम्. विरक्तश्चेद्भवेत् श्रोता गीतावाच्या परेहनि. गृहस्थश्चेत्तदा होमः कर्तव्यः कर्मशान्तये. प्रतिश्लोकं तु जुहुयाद् विधिना दशमस्य च पायसं मधुसर्पिश्च तिलान्नादिकसंयुतम्. अथवा हवनं कुर्यात् गायत्र्यासु समाहितः. तन्मयत्वात् पुराणस्य परमस्य च तत्त्वतः होमाशक्तौ बुधो हौम्यं दद्यात् तत्फलसिद्धये. नानाचित्रनिरोधार्थं न्यूनतादिकथानयोः दोषयोः प्रशमार्थं च पठेन्नाम सहस्रकं. तेन स्यात् सफलं सर्वं नास्त्यस्मादधिकं यतः. 12 ब्राह्मणान् पश्चात् भोजयेन्मधुपायसैः. दद्यात् सुवर्णं धेनुं च व्रतपूर्णत्वहेतवे. शक्तौ फलत्रयमितं स्वर्णसिंहं विदाय च तत्रास्य पुस्तकं स्थाप्यं लिखितं ललिताक्षरौ सम्पूज्यावाहनाद्यैः. तदुपचारैः सदक्षिणं वस्त्रभूषणगन्धाद्यैः पूजिताय यतात्मने. आचार्याय सुधीर्दत्वा मुक्तः स्याद्भवबन्धनैः. एवं कृते विधाने च सर्वपापनिवारणे फलदं स्यात् पुराणं तु श्रीमद्भागवतं शुभं. धर्मकामार्थमोक्षाणां साधनं स्यान्न संशयः. कुमारावूचुः इति ते कथितं सर्वं किं भूयः श्रोतुमिच्छसि. श्रीमद्भागवतेनैव भुक्तिमुक्तिकरे स्थिते. सूत उवाच इत्युक्त्वा ते महात्मानः प्रोचुर्भागवतीं कथां सर्वपापहरां पुण्यां भुक्तिमुक्तिप्रदायिनीं. शृण्वतां सर्वभूतानां सप्ताहं नियतात्मना यथा विदिततो देवं तुष्टुवुः पुरुषोत्तमं. तदन्ते ज्ञानवैराग्यभक्तीनां पुष्टता परा. तारुण्यं परमं चाभूत् सर्वभूतमनोहरं. नारदश्च कृतार्थोऽभूत् सिद्धे स्वीये मनोरथे. पुलकीकृतसर्वाङ्गः परमानन्दसंभृतः. एवं कथां समाकर्ण्य नारदो भगवत्प्रियः प्रेमगद्गतया वाचा तानुवाच कृताञ्जलिः. नारद उवाच धन्योऽस्म्यनुगृहीतोऽस्मि भवद्भिः करुणापरैः. अद्य मे भगवान् लब्धः सर्वपापहरो हरिः. श्रवणं सर्वधर्मेभ्यो वरं मन्ये तपोधनाः. वैकुण्ठस्थो यतः कृष्णः श्रवणाद्यस्य लभ्यते. सूत उवाच एवं ब्रुवति वै तत्र नारदे वैष्णवोत्तमे परिभ्रमन् समायातः. शुको योगेश्वरस्तदा
तत्राययौ षोडशवार्षिकस्तदा व्यासात्मजो ज्ञानमहाब्धिचन्द्रमाः कथावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा सदस्याः परमोरुतेजसं सद्यः समुत्थाय ददुर्महासनं प्रीत्या सुरर्षिस्तमपूजयत्सुखं स्थितो वदत्सं शृणुतामलां गिरं श्रीशुक उवाच निगमकल्पतरोर्गलितं फलं शुकमुखातमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः निगमकल्पतरोर्गलितं फलं शुकमुखातमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः धर्मप्रोजितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते अत्र कृतिभिः शुश्रूषुभिस्तक्षणात् श्रीमद्भागवतं पुराणतिलकं यद्वैष्णवानां धनं यस्मिन् पारमहंस्यमेवममलं ज्ञानं परं गीयते यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छृण्वन् प्रपठन् विचारणपरो भक्त्या विमुच्येन्नरः स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्त्ययं रसः अतः पिबन्तु सद्भाग्या मामुञ्चत कर्हिचित् सूत उवाच एवं ब्रुवाणे सति बादरायणो मध्ये सभायां हरिराविरासीत् प्रह्लादबल्युद्धव फाल्गुणादिभिः वृतः सुरर्षिस्तमपूजयच्च तान् दृष्ट्वा प्रसन्नं महदासने हरिं ते चक्रिरे कीर्तनमग्रतस्तदा भवो भवान्या कमलासनस्तु तत्रागमत्कीर्तनदर्शनाय प्रह्लादस्ताळधारी तरलगतितया चोद्धवकांस्यधारी वीणाधारी सुरर्षिः स्वरकुशलतया रागकर्तार्जुनोऽभूत् इन्द्रोवादीन् मृदङ्गं जय जय सुकराः कीर्तने ते कुमारा यत्राग्रे भाववक्ता सरसरचनया व्यासपुत्रो बभूव ननर्तमध्ये त्रिकमेव तत्र भक्त्यादिकानां नटवत्सु तेजसाम् अलौकिकं कीर्तनमेतदीक्ष्य हरिः प्रसन्नोऽपि वचोब्रवीत्तत् मत्तो वरं भाववृथाद्वृणुध्वं प्रीतः कथा कीर्तनतोऽस्मि साम्प्रतं श्रुत्वेदि तद्वाक्यमतिप्रसन्नाः प्रेमार्द्रचित्ता हरिमुचिरेते नगाः गातासु च सर्वभक्तैः येभिस्त्वया भाव्यमिति प्रयत्नात् मनोरथोऽयं परिपूरणीयः ततेति चोक्त्वान्तरदीयताच्युतः ततो न मत्तच्चरणेषु नारदः तथा शुकादीनपि तापसांश्च अतः प्रहृष्टाः परिनष्टमोहाः सर्वे ययुः पीतकथामृतास्ते भक्तिः सुताभ्यां सह रक्षिता सा शास्त्रे स्वकीयेऽपि तदा शुकेन अतो हरिर्भागवतस्य सेवनात् चित्तं समायादिः वैष्णवानां दारिद्र्यदुःखज्वरदाहितानां मायापिशाची परिमर्दितानां संसारसिन्धौ परिपातितानां क्षेमाय वै भागवतं प्रगर्जति शौनक उवाच शुकेनोक्तं कदा राज्ञे गोकर्णेन कदा पुनः सुरर्षये कदा ब्राह्मैः चिन्दिमे संशयं त्विमो सूत उवाच कृष्णनिर्घमात्रिंशद् वर्षाधिकगते कलौ नवमीतो नभस्ये च कथारम्भं शुकोऽकरोत् परीक्षित् श्रवणान्ते च कलौ वर्षशतद्वये शुद्धे शुचौ नवम्यां च
धेनुजो कथयत्कथां तस्मादपि कलौ प्राप्ते 30 वर्षगते सति ऊचुरूर्जेसिते पक्षे नवम्यां ब्रह्मणः सुताः इत्येतत्ते समाख्यातं यत्पृष्टोऽहं त्वया नग कलौ भगवती वार्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्त्येगहेतुमिह भक्तिविलासकारी सन्तःकथानकमिदं पिबतादरेण लोके हि तीर्थपरिशीलनसेवया किं कृष्णप्रियं सकलकल्मषनाशनं च मुक्त्येकहेतुमिह भक्तिविलासकारी सन्तःकथानकमिदं पिबतादरेण लोके हि तीर्थपरिशीलनसेवया किं स्वपुरुषमपि वीक्ष्य पाशहस्तं वदति यमकिल तस्य कर्णमूले परिहर भगवत्कथासु मत्तान् प्रभुरहमन्य नृणां न वैष्णवानाम् असारे संसारे विषय विषसङ्गाकुलदियः क्षणार्धं क्षेमार्थं पिबत शुकगातातुलसुधां किमर्थं व्यर्थं वो व्रजत कुपते कुत्सितकते परीक्षित्साक्षि यच्छ्रवणगदमुक्त्युक्तिकथने असारे संसारे विषय विषसङ्गाकुलदियः क्षणार्धं क्षेमार्थं पिबत शुकगातातुलसुधां किमर्थं व्यर्थं वो व्रजत कुपते कुत्सितकते परीक्षित्साक्षी यच्छ्रवणगतमुत्युक्तिकथने रसप्रवाहसंस्थेन श्रीशुके नेरिता कथा कण्ठे सम्बध्यते येन स वैकुण्ठप्रभुर्भवेत् इति च परमगुह्यं सर्वसिद्धान्तसिद्धं सपदि निगदितं ते शास्त्रपुञ्जं विलोक्य जगति शुककथातो निर्मलं नास्ति किञ्चित् पिब परसुखहेतोः 12 स्कन्धसारम् एतां यो नियततया शृणोति भक्त्या यश्चैनां कथयति शुद्धवैष्णवाग्रे तौ सम्यक् विधिकरणात् फलं लभेते यातार्त्यान्न हि भुवने किमप्यसाध्यम् इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये श्रवणविधिकथनं नाम 6ष्ठोऽध्यायः इति श्रीभागवतमाहात्म्यं समाप्तः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।